পেটের যে কোনো রকম রোগ, পেটের সমস্যা যারা বহুদিন ধরে ভোগ করছেন তারা শ্রবণ করুন এই শূল রোগ নিবারণ কবচ। আশা করি পেটের সমস্ত প্রবলেম এই কবচ ধারণ এবং শ্রবণে দূর হয়ে যায়। অথ শূল রোগ নিবারণ কবচম পার্বত্যবাচ। দেবদেবं মহাদেবं সৃষ্টিস্থিতান্তকারকं কথয়স্ব মহাদেবं কবচং শূলমর্দকम्। ईश्वरोवाच शृणु देवि प्रवक्ष्यामि वति गुज्जतरं वरं यद्भृता सृजति ब्रह्मा सृष्टिवितनते ध्रुवं यद्धृद्वा पठनद् जाति महालक्ष्मी जगत्त्रयं पठनाद्धारणात् च संहर्ता सर्वमन्त्रवित् यद्धृत्वा पठनद् गुरुबुद्धिमांश्च बृहस्पति यद्धृद्वा भगवान् शुक्र सर्वद्वैतेषु पूजितं पावनं परमदिव्यं देवनामोऽपि दुर्लभं महाशान्तिकरं स्वान्तं सर्वमङ्गलकारणं महावैदेहरं शूलकासरोगस्य शान्त्यकृत् विशेष भस्माश्च शूलं सर्वारिष्टविनाशनम् अद्भुतं कवचं देवी सर्वकामप्रसाधकं सुखदं भोगदं चैव वशीकरणमुत्तमम् अश्रुषि परं ब्रह्म कवचस्य महाकालडीसनुष्टुप्छन्द परं ब्रह्मदेवता शूलनिवारणे विनियोगः। ॐ नमो भगवते क्षीरधारणवशायिने गरुडवाहनाय शङ्खचक्रगदापद्मधारिणे दश अवतारे मम दश दिक्षु रक्ष रक्ष स्वाहा। ॐ मधुसूदनस्य धारकस्य शूलाकाशरोगाण हन हन दह दह पच पच मथ मथ ध्वंसय ध्वंसय। ॐ ह्रीं श्रीं ॐ महा असुरवधाय सुदर्शनचक्राय चूर्णय चूर्णय साङ्गिण शूलादि सर्वरोगान् नाशय नाशय निरञ्जनं कुरु कुरु स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मक्षिमामृतात्। ॐ जुं शं ॐ जं रं लं वं हं हौं हौं भगवते रुद्राय शिवाय धारकस्य शूलकासारोगान् नाशय ॐ फट् स्वाहा। ॐ हौं नमो शङ्करो नारायण धारकस्य ग्रहोरिष्टप्रशोभनं कुरु स्वाहा। ॐ हरे हरे सुदर्शन त्रिशूलेन धारकस्य रक्षतु स्वाहा। ॐ सर्वरोगान् नाशय ग्रहो भूतप्रेतपिशाचेभ्यो हन हन दह दह हुं फट् स्वाहा। ॐ हरे हरे नृसिंह मधुसूदनः चक्रपाणे गौरीपते गिरीश शङ्कर शूलबाणधारकस्य रोगं शोकं दारिद्र्यं दुर्बलं हर हर दह दह भक्ष भक्ष ध्वंसय ध्वंसय स्वाहा। ॐ ऐं ह्रीं क्लीं क्रीं कालिके स्फे स्फे धारकस्य शूलकासारोगान् नाशय नाशय खादय खादय ध्वंसय ध्वंसय सर्वानरिष्टग्रहान् छिन्दि छिन्दि कट्टखड्ग खड्गेन महाकालिके शशानवासिनि आं ह्रीं हुं फट् स्वाहा। ॐ कालिके धारकस्य धनो रत्नमश्वान् गजान् रत्नादिसुन्दर कामेनि पुत्रान् देहि जच्छ जच्छ खां खिं खुं खों ख स्वाहा। एतेतं कवचं दिव्यं कथितं शम्भुना पुरा ये पठन्ति सदा तेषां ध्रुवं न अन्नति चामरा। य इदं धारये नित्यं सर्वरक्षाकरं शुभं विशेषतः शूलिनां च सर्वारक्षां करोति वै भूतप्रेतपिशाचश्च ये च अन्न अनिष्टकारका दुरादेव पलायन्ते। कवचस्य च धारणात् भुर्जे विलिख्य स्वर्णस्त्वां धारयेद् यदि पुरुषस्य वा स्त्रियो वापि कण्ठे धृत्वा शुभं पदा। পুষ্পাঞ্জল অষ্টকং দদবা মূলন্যৈব পঠেৎ সর্বপাপ বিনির্মুক্ত রোগ শান্তিকরং পরম। অষ্টমাং মঙ্গলদিনে চতুর্দশ্যাম তথাপি বা সন্ধ্যাকালে মহেশানি লিখেন মন্ত্র সমাহিতম শ্মশানে প্রান্তরে বাপি শূন্যাগারে বিশেষতঃ মন্ত্রধারণ যোগেন লিখেন লোহ শলাকয়া তব স্নেহান ময়া প্রাক্তম ন দেয়ং যস্য কস্যচিৎ। অভক্ত্বায় ন দাতব্যম দেয়ং ধর্মপরায় চ শতমষ্টস্তরশ্চাংশ পুনশ্চর্যা বিধিস্মৃতম হবনাদীন দশাংশেন কৃত্বা সাধকত সপ্তমম ইত্বা আগমমহার্ণবে শিবব্রক্তম বিনির্গিতম শূলরোগাদি নিবারণ কবচম সমাপ্তম।